हरे कृष्णा, दंडवत प्रणाम आप सभी को। तो आज हम एक बहुत सुंदर वैष्णव गीत गाएंगे, श्री दामोदर अष्टकम। तो इसे पूरे कार्तिक मास में हम लोग गाते हैं ताकि भगवान कृष्ण हम पे शीघ्र अतिशीघ्र प्रसन्न हो। और श्रीमती यशोदा मैया ने भगवान कृष्ण को रस्सी से बांध दिया था, उन्हें उसी लीला पर आधारित पूरा दामोदर अष्टकम जो है श्री सत्यव्रत मुनि ने लिखा है। और ये बहुत ही सुंदर अष्टकम है, तो इसे रोज़ ही गाना चाहिए, शाम के समय, संध्या के समय, दीपदान करते हुए। तो हम इसे गाएंगे। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। यशोदाभियोलुकलाद्भवमानं परमेष्टमत्यन्तो दुर्गोप्या। यशोदाभियोलुकलाद्भवमानं परमेष्टमत्यन्तो दुर्गोप्या। रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं करम्बुजयुग्मेन सात्वं कनेत्रं। रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं करम्बुजयुग्मेन सात्वं कनेत्रं। मुहुश्वासकं पातिरेकाङ्ककन्ता। मुहुश्वासकं पातिरेकाङ्ककन्ता। धृतगैव दामोदरं भक्तिपदं। धृतगैव दामोदरं भक्तिपदं। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। इति दिक्स्वलीलाभिरानन्दकुन्दे स्वघोषं निमज्जन्तमाख्यापयन्तम्। इति दिक्स्वलीलाभिरानन्दकुन्दे स्वघोषं निमज्जन्तमाख्यापयन्तम्। तदीयेषितागेषु भक्तिर्जितर्थं। तदीयेषितागेषु भक्तिर्जितर्थं पुनः प्रेमतासां शता वृत्तिवन्दे। पुनः प्रेमतासां शतावृत्तिवन्दे। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। वरं देवमोक्षं न मोक्षं वदेव न चान्यं विनेयहं वरिषादपीह। वरं देवमोक्षं न मोक्षवदिं वा न चान्यं विनेयहं वरिषादपीह। इदं ते वपुर्नाथ गोपालबालम्। इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्याभिरास्तां किमन्ये। सदा मे मनस्याभिरास्तां किमन्ये। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं। इदं ते मुखाम्बोजम् अत्यन्तनीलये। इदं ते मुखाम्बोजम् अत्यन्तनीलये वृतं कुन्तलै स्निग्धरक्तैश्च गोप्या। वृतं कुन्तलै स्निग्धरक्तस्य गोप्या। मुहुश्चुम्बितं बिम्बरक्ताधरं मे, मुहुश्चुम्बितं बिम्बरक्ताधरं मे, मनस्य विरासमालं लक्ष्यलाभे, मनस्य विरासमालं लक्ष्यलाभे। नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं, नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं। नमो देव दामोदरानन्दविष्णु प्रसिद्ध प्रभो दुःखजालाब्धिमग्नं, नमो देव दामोदरानन्दविष्णु प्रसिद्ध प्रभो दुःखजालाब्धिमग्नं। कृपादृष्टिवीष्ट्यतिदीनं वदानु, कृपादृष्टिवीष्ट्यतिदीनं वदानु, गृहाणेश मामज्ञ मे दक्षिदृशा, गृहाणेश मामज्ञ मे दक्षिदृशा। नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं, नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं। कुबेरात्मजो बदमूर्तेव याद्वा त्वया मोचितो भक्तिभाजो कृतो च, कुबेरात्मजो बदमूर्तेव याद्वा त्वया मोचितो भक्तिभाजो कृतो च। तथा प्रेम भक्तिं स्वकामे प्रयक्ष, तथा प्रेम भक्तिं स्वकामे प्रयक्ष, न मोक्षे गृहो मे अस्ति दामोदरेह, न मोक्षे गृहो मे अस्ति दामोदरेह। नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं, नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं। नमस्ते अस्तु धाम्ने सुरदीप्तिधाम्ने त्वदीयोदराया विश्वस्य धाम्ने, नमस्ते अस्तु धाम्ने सुरदीप्तिधाम्ने त्वदीयोदराया विश्वस्य धाम्ने। नमो राधिकायाय त्वदीया प्रियाय, नमो राधिकायाय त्वदीया प्रियाय, नमो राधिकाय त्वदीया प्रियाय, नमो राधिकाय त्वदीया प्रियाय, नमो अनन्तलीलाय देवाय तुभ्यं, नमो अनन्तलीलाय देवाय तुभ्यं। नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं। यशोदाभियोलुकलाद्भवमानं, यशोदाभियोलुकलाद्भवमानं, परमिष्टमात्यन्तो दोदुत्य गोप्या, नमामीश्वरं सच्चिदानन्दरूपं रसत्कुण्डलं गोकुले भ्राजमानं। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। जय राधा दामोदर, राधा दामोदर। यशोदा दामोदर श्री राधे। जय जय प्रभुपाद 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 जय श्रील प्रभुपाद जय जय गुरुदेव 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 जय श्रील गुरुदेव। निताई गौर हरि बोल हरि बोल हरि बोल निताई गौर हरि बोल। श्री श्री दामोदर अष्टकम की जय, श्री प्रभुपाद की जय। अब हम इसका अनुवाद पढ़ेंगे ताकि हम इसे अच्छे से समझ के गा पाएँ हमेशा। जिनके सर्वेश्वर सच्चिदानंद स्वरूप हैं, जिनके कपोलों पर मकराकृत कुंडल हिल डुल रहे हैं, जो गोकुल नामक दिव्य धाम में परम शोभायमान है, जो दधी भांड फोड़ने के कारण माँ यशोदा के डर से उखल से दूर दौड़ रहे हैं, किंतु उनसे भी अधिक वेगपूर्व दौड़कर जिन्हें माँ यशोदा ने पकड़ लिया है, ऐसे भगवान दामोदर को मैं अपना विनम्र प्रणाम अर्पित करता हूँ। माँ के हाथ में लठियाँ देखकर वे रोते रोते बारंबार अपनी आँखों को अपने दोनों हस्त कमलों से मसल रहे हैं। उनके नेत्र भय से विह्वल हैं। रुदन के आवेग में सिसकियाँ लेने का कारण उनकी त्रिरेखा युक्त कंठ में पड़ी हुई सोन मोतियों की माला कंपित हो रही है। उन परमेश्वर भगवान दामोदर का, जिनका उदर रस्सियों से नहीं अपितु यशोदा माँ के वात्सल्य प्रेम से बंधा है, मैं प्रणाम करता हूँ। जो ऐसी बाल्य लीलाओं के द्वारा गोकुलवासियों को आनंद सरोवरों में डुबोते रहते हैं और अपने ऐश्वर्य ज्ञान में मग्न अपने भक्तों के प्रति यह तथ्य प्रकाशित करते हैं कि उन्हें भय आदर की धारणाओं से मुक्त अंतरंग प्रेमी भक्तों द्वारा ही जीता जा सकता है, ऐसे भगवान दामोदर को मैं कोटि कोटि प्रणाम करता हूँ। हे प्रभु, यद्यपि आप हर प्रकार के वर देने में समर्थ हैं, तथापि मैं आपसे न तो मोक्ष अथवा मोक्ष के चरम सीमा रूप वैकुंठ में शाश्वत जीवन और न ही कोई अन्य वरदान मांगता हूँ। हे नाथ, मेरी तो बस इतनी ही इच्छा है कि आपका यह वृंदावन का बाल गोपाल रूप मेरे हृदय में सदा प्रकाशित रहे, क्योंकि इसके अतिरिक्त मुझे किसी अन्य वरदान से प्रयोजन ही क्या है। हे प्रभु, लालिमा युक्त कोमल श्याम वर्ण के घुंघराले बालों से घिरा हुआ आपका मुखमंडल माँ यशोदा के द्वारा बारंबार चुंबित हो रहा है और आपके होंठ बिम्फल की भांति लाल हैं। आपके मुखमंडल का यह सुंदर दृश्य मेरे हृदय में सदा विराजित रहे। लाखों प्रकार के दूसरे लाभों को की मुझे कोई आवश्यकता नहीं। हे भगवान, मैं आपको प्रणाम करता हूँ। हे दामोदर, हे अनंत, हे विष्णु, हे नाथ, हे मेरे प्रभु, मुझ पर प्रसन्न हो जाइए। मैं दुखों के सागर में डूबा जा रहा हूँ। मेरे ऊपर अपनी कृपा दृष्टि की वर्षा करके मुझे दीनहीन शरणागत का उद्धार कीजिए और मैं मेरे नेत्रों के समक्ष प्रकट हो जाइए। हे भगवान दामोदर, जिस प्रकार आपने दामोदर रूप से नल कुबेर और मणिग्रीव नामक कुबेर पुत्रों को नारद के शापों से मुक्त कर उन्हें अपना महान भक्त बना लिया था, उसी प्रकार आप मुझे भी अपने प्रेम भक्ति प्रदान कीजिए। यही मेरा एकमात्र आग्रह है। मुझे किसी प्रकार के मोक्ष की कोई इच्छा नहीं है। हे भगवान दामोदर, मैं सर्वप्रथम आपके उदर को बांधने वाली दीप्तिमान रस्सी को प्रणाम करता हूँ। आपकी प्रियतमा श्रीमती राधा रानी के चरणों में मेरा सादर प्रणाम है और अनंत लीलाएँ करने वाले आप परमेश्वर को मेरा प्रणाम है। Thank you so much. Guru Maharaj की जय, श्री प्रभुपाद की जय, आप सब भक्तों की जय। हरे कृष्णा, दंडवत प्रणाम आप सभी को।